मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अग्रे सूत्रं किं वर्तते? किं सूत्रं पाठनीयम् अग्रे? कुप्पो कप्पौ च इति खलु? तत्र पश्यतु, कुप्पोः कप्पौ च इति। यद्यपि नृन् पाहि इत्यत्र नृ पाहि इति नृन्पे इति सूत्रेण ऋत्वम् आगतं, तथा च अनन्तरम् अत्रानुनासिकः पूर्वस्य तु वा अनुनासिकात् परोनुस्वारः इत्यादिकं सर्वमपि आगच्छति। तथा च तत्र किं भवति, नृ इत्यवस्थायां कर्वसानयोः विसर्जनीयः इति विसर्गः आगतः। तदा विसर्जनीयस्य सः इति सूत्रेण विसर्गस्य सकारः भवितव्यः विसर्जनीयस्य सः इति चेत् तत्र अपवादसूत्रं वदति कुप्पोः कप्पौ च इति। कुप्पोः कप्पौ च इति अत्र कुप्पोः कप्पौ च इत्यस्य अयम् अभिप्रायः। कवर्गे कुप्पोः इत्युक्ते कवर्गे पवर्गे च परे विसर्जनीयस्य क्रमात् जिह्वामूलीय उपद्मानीयौ स्तः। कप्पौ इत्युक्ते जिह्वामूलीय उपद्मानीयौ। तथा च एवं सूत्रार्थः लब्धः। तथा च इदानीं किं भवति, अत्र विसर्गस्य सकारः न भवति, कप्पौ भवतः। अर्थात् कप्पौ नाम जिह्वामूलीयः अथवा पवर्गे परे उपद्मानीयः भवति इति। तथा च अत्र अपवादः इत्युक्तवन्तः। अपवादस्य विषयः अहं पूर्वमेव उक्तवान्। तत्र अनेकाल्शित् सर्वस्य ङिच्च इत्यादिषु एव अहं तत्र अपवादः इत्युक्ते किमर्थं किञ्चित् सूत्रम् अपवादः भवति। अपवादः किमर्थं भवति इत्युक्ते निरवकाशत्वात्। यदा सूत्रं निरवकाशं भवति तदा अपवादः भवति इति। तदेव अत्र न्यायेन पूर्वमपि इमं न्यायम् उक्तवान् अहम्। अत्र दीक्षितकार एव लिखति न्यायं, येन नाप्राप्तं न्यायेन विसर्जनीयस्य सः इत्यस्य अपवादः अयं, न तु शर्परे विसर्जनीयः इति। अर्थात् अयम् अभिप्रायः येन नाप्राप्त इति न्यायः वर्तते कश्चन तस्य न्यायस्य अभिप्रायः येन नाप्राप्ते यो विधिः आरभ्यते स तस्य अपवादः इति। अत्र येन नाप्राप्ते यो विधिः आरभ्यते इत्यत्र प्राप्ते इत्यत्र आपलृधातोः प्रा उपसर्गपूर्वकः तप्रत्ययः भावार्थकः वर्तते। तथा च प्राप्ते इति। येन इत्यत्र कर्तृर्थे तृतीया आगता तत्र। तथा च येन नाप्राप्ति यत्कर्तृक अप्राप्तिः, अर्थात् यत्कर्तृक अप्राप्तिः येन न अप्राप्ते, यत्कर्तृक अप्राप्तिः न अर्थात् भवत्येव। अर्थात् तत्र नञ्द्वयं वर्तते। अप्राप्ते इत्यस्य प्राप्तिः अर्थः, अप्राप्ते इत्यस्य प्राप्तिः न भवति इति। न अप्राप्ते इत्युक्ते तत्र न भवतीति न अर्थात् भवत्येव। अर्थात् कश्चन नियमः वर्तते, द्वौ नञौ प्रकृतम् अर्थं सातिशयं गमयतः इति। एवम् अभिप्रायः। द्वौ नञौ यत्र नञ्द्वयं भवति चेत् सः प्रकृतमर्थं सातिशयं भवत्येव इति अर्थं गमयति। अत्र प्राप्तिः नाम भवति इत्यर्थः। न भवति इत्यस्य प्राप्तिः न भवति इति। न भवति न भवति इत्युक्ते भवत्येव इत्यर्थः। तद्वत् अत्रापि प्राप्तिः इत्युक्ते भवति इत्यर्थः। न प्राप्तिः इत्युक्ते न भवति इत्यर्थः। तथा च तत्र किं भवति इदानीं अत्र येन नाप्राप्ते इत्यस्य अयम् अभिप्रायः भवति। येन नाप्राप्ते
येन न प्राप्ते इत्यस्य अयम् अभिप्रायः। तथा च यस्य प्राप्तिः न भवति इति न भवत्येव इत्यर्थः। तथा च इदानीम् उदाहरणार्थं पश्यामश्चेत् यत्र कृष्ण एकत्वम् इत्यस्ति, कृष्ण एकत्वम् इत्यत्र कृष्ण इत्यस्ति, कृष्ण एकत्वम् इत्यत्र यद्यपि किं भवति तत्र वृद्धेः अवकाशः विद्यते, तत्र वृद्धेः तथैव अचः अर्थात् किं गुणस्यापि गुणस्यापि विद्यते, तत्र गुणस्यापि अवकाशः विद्यते। तथा च गुणस्यापि अवकाशः विद्यते इति कृत्वा येन न प्राप्ते, आद्गुणः इत्यनेन न प्राप्ते यो विधिः आरभ्यते, अर्थात् कः विधिः, वृद्धिः इति विधिः, वृद्धिरेचि इति विधिः आरभ्यते, सः विधिः वृद्धिरेचि इति विधिः तस्य अपवादः। तद्वत् अत्रापि किं भवति इत्युक्ते येन न प्राप्ते, अत्र नृः पाहि इत्यवस्थायां विसर्जनीयस्य सः इत्यनेन न प्राप्ते यो विधिः आरभ्यते, अत्र कुप्पो कप्पौ च इति विधिः आरभ्यते। तथा च सः विधिः तस्य अपवादः इति भवति। तस्य इत्युक्ते विसर्जनीयस्य सः इत्यस्य अपवादः इति। तथा च विसर्जनीयस्य सः इत्यस्य अपवादः भवति इति कृत्वा तत्र इदं सूत्रम् अपवादसूत्रम् इति कथ्यते। परन्तु अत्र अपवादः इत्युक्ते अपवादः कदा भवति, अपवादः निरवकाशत्वे एव अपवादः भवति, निरवकाशत्वे एव। तथा च निरवकाशत्वे अपवादः भवति इति कृत्वा अत्र अपरं सूत्रं विद्यते। अपरं सूत्रं शर्परे विसर्जनीयः इत्यस्ति। शर्परक कै कर्वर्णे परे, शर्परक कर्वर्णे परे विसर्जनीयस्य विसर्जनीय एव भवति इति अग्रे सूत्रम् आगच्छति। अर्थात् इदानीं वासः क्षौमम् इत्यस्ति इति मन्यताम्। वासः इत्यत्र विसर्गः विद्यते, क्षौमम् इत्यत्रापि ककारः कर्वर्णः, तस्मात् परे शकारः विद्यते, सः शर्वर्णः। शर्परक कर्वर्णे परे विसर्गस्य विसर्ग एव भवति इति वक्ति। तथा च वासः क्षौमम् इत्यवस्थायाम् अपि यथा येन न प्राप्ते इति न्यायेन विसर्जनीयस्य सः इत्यस्य अपवादः भवति, तद्वत् शर्परे विसर्जनीयः इत्यस्यापि अपवादः अयं भवति, इदं सूत्रं भवति इति उच्यताम् इति चेत् न भवति। कुतः इत्युक्ते निरवकाशत्वे एव अपवादः भवति। यदा निरवकाशः संजायते, परन्तु कुप्पो कप्पौ च इति शर्परे विसर्जनीयस्य इत्यस्य तु अपवादः न भवति। कुतः, कक्करोति इत्यस्ति, कक्करोति इत्यत्र शर्परे विसर्जनीयः इत्यस्य अवकाशः नास्ति। कुतः, तत्र शर्परकत्व अभावात्। कर्वर्णे परे अपि तस्य शर्परक कर्वर्णस्य परे एव शर्परे विसर्जनीयः इति भवति, परन्तु तत्र कक्करोति इत्यत्र तस्य अवकाशः नास्ति, अर्थात् शर्परे विसर्जनीय इत्यस्य, परन्तु कुप्पो कप्पौ च इत्यस्य अवकाशः वर्तते। अतः अयम् अर्थात् इदं सूत्रं कुप्पो कप्पौ च इति सूत्रं सावकाशसूत्रं वर्तते। अतः तत्र शर्परे विसर्जनीयः इत्यस्य अपवादः न भवति, अपि तु विसर्जनीयस्य सः इत्यस्यैव अपवादः भवति इत्यभिप्रायः। अवगतं वा? एवं भो अवगतं? हा, अनन्तरं तत्र वाक्यं पठामि। नृन्पे, नृन् इत्यस्य रुः स्याद्वापकारे परे कुप्पो कप्पौ च कवर्गे पवर्गे च परे विसर्जनीयस्य क्रमात् जिह्वामूलीय उपद्मानीयौ स्तः चाद्विसर्गः, तत्र चकारः वर्तते, तेन विसर्गः अपि भवति इति, अर्थात् विकल्पः इत्यर्थः। यदा कप्पौ भवतः तदा विसर्गः न भवति, यदा न भवतः तदा विसर्गः भवति। तथा च एवम् अभिप्रायः भवति। अनन्तरं तत्र वक्ति येन न प्राप्तन्यायेन विसर्जनीयस्य सः इत्यस्य अपवादः अयं, न तु शर्परे विसर्जनीयः इत्यस्य, तेन
वासः क्षौमम् इत्यादौ विसर्ग एव भवति इत्यर्थः। अवगतं खलु? अनन्तरं नृन् पाहि तत्र पञ्चरूपाणि भवन्ति। नृन् पाहि, नृः पाहि, नृः पाहि, नृन् पाहि, नृन् पाहि इति तत्र ऋत्वमेव विकल्पः, अतः नृन् पाहि इत्येव तिष्ठति इति। तथा च अनन्तरं सूत्रं विद्यते कानाम्रेडिते। आम्रेडितं तत्र तस्य परम् आम्रेडितम् इति द्विरुक्तस्य परम् आम्रेडितम् इति पूर्वम् आगतं वर्तते। एवं वा? सत्यं। तथा च कानाम्रेडिते तत्र कान्नकारस्य रुः स्यात् आम्रेडिते परे कान् इत्यत्र विद्यमाननकारस्य ऋत्वं भवति कदा आम्रेडिते परे। तथा च कान् इत्यस्ति द्विरुक्तं परम् आम्रेडितं। तथा च कान् इत्यत्र पूर्वनकारस्य ऋत्वं भवति इत्यर्थः। तथा च ऋत्वे कृते किं भवति? तत्र करवसानयोः विसर्जनीयः इति विसर्गः भवति। तत् पूर्वमेव अत्र रुप्रकरणे किं किं भवितव्यं तत्सर्वमपि अत्रानुनासिकः पूर्वस्य तु वा अनुनासिकात् परोनुस्वारः इत्यादयः। तथा च तत्र विसर्गः आगतः। यदा विसर्गः आगतः तदा किं भवति? तत्र विसर्गस्य कुप्पौ कप्पौ च इति सूत्रेण जिह्वामूलीयः प्राप्तः, जिह्वामूलीयं प्राप्तं, परन्तु तदपवादं सम्पुंकानां सो वक्तव्यः इति वार्तिककारेण तन्मते किं भवति? कान् नकारस्य यः विसर्गः वर्तते तस्य सकार एव आगत्य कांस् कान् इति रूपं भवति। एवम् अवगतम्? अथवा अन्यदपि वक्त्यत्र, अथवा अन्यदपि कस्कादिषु च इति, अर्थात् सम्पुंकानां सो वक्तव्यः इति सः भवति। यद्वा इति वक्ति, यद्वा अर्थात् अत्र सम्पुंकानां सो अयम् अभिप्रायः अस्य सम्पुंकानां सो वक्तव्यः इत्यत्र कान् इत्यस्य ग्रहणं निरर्थकम् इति वक्ति, निरर्थकम् इति। कुतः इत्युक्ते सम्पुं एतयोः अलम् कान् इति निष्फलमेव इति। कुतः? तत्र कस्कादिषु च इति सूत्रेणैव सकारः भवति इति। तत्कथमित्येत् तत्र सूत्रं कस्कादिषु च द्विपदात्मकं सूत्रं वर्तते, कस्कादिषु च इति। अत्र इणः इत्यनुवर्तते, इणो प्रगृह्यस्यानुनासिक, तत्र इणः इति कस्मात् सूत्रात् इणः इत्यनुवर्तते तत् पश्यामः अनन्तरम्। इणः इत्यनुवर्तते। तथा च तत्र इणः येषु इणः कस्कादिषु, कस्कादिषु इति सप्तमी वर्तते। तथा च इणः इत्यनुवर्तते पञ्चम्यन्तं। विसर्जनीयस्य सः इत्यतः विसर्जनीयस्य इत्यप्यनुवर्तते। कस्कादिषु इति विषयसप्तमी वर्तते। तथा च कस्कादिगणे इणः परस्य विसर्गस्य शः स्यात् इति। कस्कादिगणे, कस्कादिषु इत्युक्ते कस्कादिगणे, कुप्पौ कप्पौ च इत्यस्य अपवादः इदं सूत्रं। तथा च येषु इणः उत्तरस्य, इणः परस्य विसर्गस्य शः स्यात्। अनन्तरं तत्र च इति वर्तते, च इति, च इत्यस्य अयम् अभिप्रायः, च इत्यत्र सोपदादौ इत्यतः सः इति अनुवर्तते। कस्कादिषु अनिणः, अनिणः इत्युक्ते इण् वर्णः न भवति चेत् अनिणः शः न भवति, अपि तु सत्वं भवति इति। अन्यस्य तु सः एव इति, अन्यस्य तु सः। तथा च एवं सूत्रार्थः इदानीं येषु इणः उत्तरस्य विसर्गः शः स्यात्, विसर्गस्य शः स्यात्, अन्यस्य तु सः स्यात् इति। इदानीं कस्कादिगणे अयमपि वर्तते कांस्कान् इति। तथा च तत्र इणः परस्य विसर्गस्य षत्वं भवति, इणः परस्य विसर्गस्य। तत्र उदाहरणं भवति धनुष्कपालम् इति। धनुः कपालम् इत्यस्ति। धनुः इत्यत्र नु इत्यत्र नकारोत्तर उकारः इण् वर्णः, तस्मात् परे विसर्गः वर्तते, परन्तु परे तत्र विसर्गस्य षत्वं भवति। तथा च धनुष्कपालम् इति भवति रूपम्। एवं सर्पिष्कुण्डिका इत्यस्ति।
सर्पिष्कुण्डिका इत्यत्रापि सर्पिः इत्यस्ति, तत्र सर्पिः इत्यत्र इकारः इण् वर्णः, तस्मात् परे विसर्गः विद्यते, तत्र किं भवति, अनेन सूत्रेण षत्वं भवति। यदा तु इण् वर्णात् परे विसर्गः न भवति चेत् तदा उदाहरणार्थं काम्हः स्कान् इत्यस्ति, काम्हः कान् इति, काम्हः इत्यत्र विसर्गः विद्यते, इणः परे नास्ति, अतः अन्यस्य तु सः एव इत्युक्तत्वात् सकारः भवति। यदा सकारः भवति तदा कांस्कान् इति रूपं सिद्ध्यति। तथा च कस्कादिगणे एव पाठात् अनेनैव सूत्रेण सत्त्वे सिद्धे अत्र संपुंकानाम् इत्यत्र कान् इत्यस्य ग्रहणं निष्फलम् इति वदति। अतएव यद्वा इति अस्वारस्यं सूचितवान्। परन्तु धनुष्कपालम् इत्यत्र विद्यमान धनुष्कपाल इति पदं कस्कादिगणे नान्तर्भूतं। सर्पिष्कुण्डिका इत्यादिकं वर्तते, परन्तु धनुष्कपालम् इति नास्ति। तथापि आकृतिगणोऽयं तद्वदाकारः वर्तते इति कृत्वा अनेनैव सूत्रेण भवति इति ज्ञातव्यम् इत्यभिप्रायः। एवम् अवगतं वा भोः? अनन्तरं किं सूत्रम्, असंहितायाम् इति संहितायाम् अधिकारसूत्रमिदम् अधिक्रियते इत्यर्थः। अनन्तरं सूत्रं विद्यते छे च इति, ह्रस्वस्य चे परे तुगागमः स्यात् संहितायाम् इति। ह्रस्वस्य पिति कृति तुक् इति सूत्रेण ह्रस्वस्य इत्यनुवर्तते, एवं तुक् इत्यप्यनुवर्तते। तथा च संहितायाम् इति अधिकारसूत्रं वर्तते। तत्र किं भवति, ह्रस्वस्य छे परे तुगागमः स्यात् संहितायाम् इति। तथा च तुगागमः भवति चेत् तर्हि किं भवति, उदाहरणं किं वर्तते तत्र, स्वच्छाया इति, स्वछाया, स्व इत्यवस्थायां वकारोत्तर अकारः ह्रस्वः, अनन्तरं विद्यते छाया इत्यत्र छकारः, तथा च तत्र किं भवति, तुगागमः भवति। तुगागमे कृते स्वत् छाया इति भवति। स्वत् छाया इत्यवस्थायाम् अत्र यद्यपि स्वत् इत्यत्र तकारस्य स्तोश्चुनाष्टुः इति श्चुत्वं कर्तव्यं, परन्तु श्चुत्वस्य असिद्धत्वात् जष्ट्वं भवति। जष्ट्वं सपादसप्ताध्याय्यां विद्यते, जलां जशोन्ते इति। अतः तत्र दकारः पूर्वम् आगच्छति, ततद तृतीयवर्णः। तथा च दकारे आगते तदा स्वद् छाया इति भवति। ततः तत्र चर्त्वः कर्तव्यः, परन्तु चर्त्वः कर्तव्यः अर्थात् खरीचा इति चर्त्वः, परन्तु खरीचा इति चर्त्वस्य असिद्धत्वात् पूर्वं श्चुत्वं भवति। तथा च किं भवति तदा, श्चुत्वं भवति चेत् स्वज् छाया इति भवति, स्वज् छाया इति। अनन्तरं खरीचा इति चर्त्वम् आगत्य चर्त्वेन किं भवति, स्वच् छाया, स्वच्छाया इति रूपं भवति। अत्र चोक्कुः इति कुत्वं न भवति। पुनः चवर्गस्य कुत्वं विधीयते, यद्यपि चोक्कुः इति कुत्वं न भवति। कुतः इत्युक्ते तत्र असिद्धत्वात्। अत्र श्चुत्वः यः श्चुत्वं कृतं वर्तते, श्चुत्वं तावत् असिद्धं वर्तते तत्र, अतः तत्र न भवति इत्यभिप्रायः। तथा च तत्र वाक्यं पठामि, संहितायाम् इत्यधिकृत्य छे च ह्रस्वस्य चे परे तुगागमः स्यात् संहितायां श्चुत्वस्य असिद्धत्वात् जष्ट्वेन दः, ततश्च ततः चर्त्वस्य असिद्धत्वात् पूर्वं श्चुत्वेन जः, तस्य चर्त्वेन चः श्चुत्वस्य असिद्धत्वात्, चः श्चुत्वस्य असिद्धत्वात् चोक्कुः इति कुत्वं न, कुत्वमपि न भवति तत्र। कुतः, तत्र श्चुत्वम् आगतमित्येव न जानाति तत् सूत्रं, चोक्कुः इति सूत्रम्, अतः असिद्धत्वात् तत्र न भवति। तथा च स्वच्छाया इति रूपम्, एवमेव शिवच्छाया इत्यप्यपरं रूपं वर्तते। अनन्तरं सूत्रं किं वर्तते, आङ्माङ्गोश्च दीर्घात्, एवं किं सूत्रं वर्तते,
एवञ्च पदान्ताद्वा त्रीण्येव सूत्राणि अवशिष्टानि भवति। इदानीमलं श्वः कुर्मः, श्वः समापयामः हल्सन्धिं। भवतु भवतु। नमः